गणपति ध्यानम्। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ महागणपतये नमः। రుద్ర ప్రశ్నం ఆరంభం. ॐ शं च मे मयश्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे जन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घादित्तं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूढा च मे सुदिनं च मे। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवभुतो दरिषवे नमः। नमस्ते अस्त्वधन्वने बाहुभ्यामुदते नमः। या तजिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या जातवतजानो रुद्रमृडज। या ते रुद्र शिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तमजा गिरिशन्ताभिजागशीः रामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरुमायुंसेः पुरुषं जगत् शिवे नवचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषग् अहीगिश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्तां लो अरुण उत बभ्रः सुमङ्गलः। ये चेमागं रुद्रा अभितो दिक्षु श्रुताः सहस्रशो वैशाखं हेडलीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडजातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। असो ये अस्य सत्त्वा हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयोरात्रिजोर्ज्याम् याश्च ते हस्तरिषवः पराता भगवो वपः अवतत्यधनुस्त्वगं सहस्राक्षशतेषु ते। निशीर्जशल्यानां मुखा शिवो नः सुमना भव विज्यन्धनः कपर्जिनो विशल्यो बाणवागं हुत अनेशन्नस्येषव आहुरस्य निषङ्गतिः। याते हेतर्मेषुष्टमहस्ते बभूवते धनुः तजास्मान् विश्वतस्त्वमयक्ष्मजा परिभुज। नमस्ते अस्त्वायुधाजानातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। असो जयुषुभिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराजत्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विन्ध्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय आततामिने क्षेत्राणाम् पतये नमो नमः सूतायाहन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पतये नमो नमः उच्चैर्घोराय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनाम् पतये नमः नमः सहमानाय व्याधिनाम् व्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिणजिषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पतये नमो नमो निषेरवे परिचराचारण्यानाम् पतये नमो नमः श्रीकामिभ्यो जिघागं सद्भ्यो मुष्मताम् पतये नमो नमो सिमद्भ्यो नक्तञ्चरद्भ्यः प्रगन्तानाम् पतये नमो नमः वृष्णेषिणे गिरिचराजकुलञ्चानाम् पतये नमो नमः जिषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च जानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उपनाभ्यस्त्रिगंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो बाध्याक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रसकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुगद्भ्यो धन्वगद्भ्यश्च वो नमो नमो मृगजुभ्यः स्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय तेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च पर्षेजसे च नमो वृद्धाय च संवृध्वने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च सेभ्याय च नमः पूर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्गाय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चापसान्याय च नमो मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशु रथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धिष्णवे च प्रमृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे तेषुधिमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो।